येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अथ सप्तमोऽध्यायः द्वितीयः पादः। पार्ट् 2। तासि च रूपः अचस्तास्वत्थल्यनिटो नित्यम् उपदेशे त्वतः ऋतो भारद्वाजस्य अभूथा ततन्थ जगृम्भ ववर्धेति निगमे विभाषा सृजिदृशोः इडत्यर्ति व्ययतीनां वस्वेकाजाद्घसां विभाषा गमहनविदविषां सनिससनिवांसं रुद्धनोः स्ये ऐञ्जेः सिचि स्तु सुधूभ्यः परस्मैपदेषु यमरमनमातां सक् च स्मि पूङ्रञ्ज्वशां सनि किरश्च पञ्चभ्यः रुदादिभ्यः सार्वधातुके ईशः से ईडजनेर्ध्वे च लिङः सलोपोऽनन्त्यस्य अतो येयः आतो ङितः आनेमुक् ईदासः इष्टन आविभक्तौ रायो हलि युष्मदस्मदोरनादेशे द्वितीयायां च प्रथमायाश्च द्विवचने भाषायां योचि शेषे लोपः वपर्यन्तस्य युवावौ द्विवचने यूयवयौ जसि त्वाहौसौ तुभ्यमह्यौ ङयि तव ममौ ङसि त्वमावेकवचने प्रत्ययोत्तरपदयोश्च त्रिचतुरोः स्त्रियां त्रिसु चतुस्रु अचिर ऋतः जराया जरसन्यतरस्यां त्यदादीनामः किमः कः कुतिहोः क्वाति तदोस्सः सावनन्त्ययोः अदस औसुलोपश्च इदमोमः दश्च यः सौ इदोय् पुंसि अनाप्यकः हलिलोपः मृजेर्वृद्धिः अचो णिति अत उपधायाः तद्धितेष्वचामादेः किति च इति पाणिनीयसूत्रपाठे सप्तमाध्यायस्य द्वितीयः पादः।